भविष्यपुराणम् उत्तरपर्व सप्तनवतितमोऽध्यायः। शिवचतुर्दशी व्रत माहात्म्यवर्णनम्। श्रीकृष्ण उवाच शृणुष्व वहीतो राजन् वक्ष्ये माहेश्वरं व्रतं त्रिषु लोकेषु विख्यातं नाम्ना शिवचतुर्दशी। मार्गशीर्षत्रयोदश्यां सितायामेकभुङ्नरः मासेष्वन्येषु वा राजन् पार्थ एवं न कारयेत्। चतुर्दश्यां निराहारः समभ्यर्च्य महेश्वरं सौवर्णं वृषभं दत्त्वा वक्ष्यामि च परेहणि। एवं नियमकृत् सुप्त्वा प्रातरुत्थाय मानवः कृतस्नानजपपश्चात् उमया सह शङ्करं पूजयेत् कुसुमै शुक्लैर्गन्धधूपानोलेपनैः। पादो नमः शिवायेति शिरः सर्वात्मने नमः। ललाटं तु त्रिनेत्राय नेत्राणि हरये नमः। मुखमिन्दुमुखायेति तथेशानाय चोदरं पार्श्वे चानन्तधर्माय ज्ञानरूपाय वैकटिम्। ओरोचानन्त्यवैराग्यं जानुनी चार्चयेद्बुधः। प्रधानाय नमो जङ्घे गुल्फो व्योमात्मने नमः। व्योमव्योमात्मरूपाय पृष्ठमभ्यर्चये नरः। नमः सृष्ट्यै नमस्तुष्ट्यै पार्वतीं चापि पूजयेत्। ततश्च वृषभं हैमं मुदकुम्भसमन्वितं शुक्लमाल्याम्बरयुतं पञ्चरत्नविभूषितं भक्ष्यैर्नानाविधैर्युक्तं ब्राह्मणाय निवेदयेत्। प्रीयतां देवदेवोऽत्र सद्यो जातपिनाकधृक्। पृषदाज्यं च सम्प्राश्य स्वप्याद्भूमा ऊदङ्मुखः। पञ्चदश्यां ततः प्रातः सर्वमेतत् समाचरेत्। तर्पयित्वा ततोऽन्नेन ब्राह्मणान् चक्तितः शुभान् सुहृत्पदातिसहितः पश्चाद्भुञ्जीत वाग्यतः। ततः कृष्ण चतुर्दश्याम् एतत् सर्वं समाचरेत्। चतुर्दशीषु सर्वासु कुर्यात् पूर्ववदर्चनम्। ये च मासे विशेषास्योस्तान्निबोध क्रमादिह। मार्गशीर्षादिमासेषु स्वपन्नेतानुदीरयेत्। शङ्कराय नमस्तुभ्यं नमस्ते करवीरक। त्र्यम्बकाय नमस्तुभ्यं महेश्वरमतः परम्। नमस्तेऽस्तु महादेव स्थाणवे च ततः परम्। नमः पशुपते नाथ नमस्ते शम्भवे नमः। नमस्ते परमानन्द नमः सोमार्धधारिणे। नमो भीमाय चोग्राय त्वमहं शरणं गतः। गोमूत्रं गोमयं क्षीरं दधिः सर्पे कुशोदकं पञ्चगव्यं तथा बिल्वं यवागोक्षीरवारिजम्। तिलांश्च कृष्णान् विधिवत् प्राश्नीयात् समुदाहृतान्
प्रतिमासं चतुर्दश्याम् एकैकं प्राशनं स्मृतम्। मन्दारैर्मालतीभिश्च तथा धत्तूकैरपि सिन्धुवारैरशोकैश्च मल्लिकाकुब्जपाटलैः अर्कपुष्पैः कदम्बैश्च शतपत्रैस्तथोत्पलैः करवीरैश्च राजेन्द्र तथा पूज्य महेश्वरः एकैकेन चतुर्दश्याम् अर्चयेत् पार्वतीपतिं। पुनश्च कार्तिके मासी सम्प्राप्ते तर्पयेद्विजान्। अन्नैर्नानाविधैर्भक्ष्यैर्वस्त्रैर्माल्यविभूषणैः कृत्वा नीलं वृषोत्सर्गं श्रुत्युक्तविधिना नरः। उमामहेश्वरं हैमं वृषभं च गवासः मुक्तफलाष्टकयुतं सितनेत्रपटावृतं सर्वोपस्करयुक्तायां शय्यायां विनिवेदयेत्। उदकुम्भयुतं तद्वच्चालितन्दुलसंयुतं स्थाप्य विप्राय शान्ताय वेदव्रतपराय च चेष्टसामविदेयं न च कुर्वन्ति ते क्वचित्। अव्यङ्गाय च सौम्याय सदा कल्याणकारिणे सपत्नीकाय सम्पूज्य माल्यवस्त्रविभूषणैः न शाट्यं कुर्वीत कुर्वन् लोभात्पतत्यदः। अनेन विधिना यस्तु कुर्याच्चिव चतुर्दशीं सोऽश्वमेधसहस्रस्य फलं प्राप्नोति मानवः। ब्रह्महत्यादिकं पापं यदत्रामुत्र वा कृतं पितृभिर्मातृभिर्वापि तत्सर्वं नाशमाप्नुयात्। दीर्घायुरारोग्यकुलाभिवृद्धेर् अत्राक्षयान्यत्र चतुर्भुजस्वम्। गणाधिपत्यं दिवि कल्पकोटिं स्वर्गे उषित्वा पदमेति शम्भोः। न बृहस्पतिरप्यत्मन्नरस्य फलम् इन्द्रो न पितामहोऽपि वक्तुं न च सिद्धगुणोरप्यलं न वाहं यदि जिह्वायुतकोट्यपीह वक्त्रे। भवत्यमरवल्लभपठति य स्मरेद्वा सदा शृणोत्यपि विमत्सर सकलपापनिर्मोचनीम्। इमां शिवचतुर्दशीममरकामिनी कोटयः स्तुवन्ति दिवि नन्दिता किमु समाचरेद्यः सदा। या पार्थनारी कुरुतेति भक्त्या भर्तारमापृच्य शुभं गुरुं वा सापि प्रसादात् परमेश्वरस्य परं पदं याति पिनाकपाणेः। परं पदं याति पिनाकपाणेः। इति श्रीभविष्ये महापुराण उत्तरपर्वणि श्रीकृष्णयुधिष्ठिरसंवादे शिवचतुर्दशी व्रतवर्णनं नाम 97तमोऽध्यायः।